श्रीवेङ्कटेश वज्रकवचस्तोत्रम्। नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोऽवतु। प्राणेशः प्राणनिलयः प्राणं रक्षतु मे हरिः। आकाशराट्सुतानाथ आत्मानां सदावतु। देवदेवोत्तमः पायात् देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः। पालयेन्मामकं कर्म साफल्यं न प्रयच्छतु। ये तद्वज्रकवचम् अभेद्य वेङ्कटेशुतुः। सायं प्रातः पठेन्नित्यं मृत्युं तरति निर्भयः। इति श्रीवेङ्कटेश वज्रकवचस्तोत्रं सम्पूर्णम्।